Om Sai Ram. With the divine blessings of Bhagavan, we, the students of Bhagavan, have brought out this Rudram tutorials for the common man to learn it in an easy way in a very short time. So in the process, in many places, we have deliberately not followed the traditional way of learning or the Sanskrit grammar part, because our aim is that maximum number of people should get benefit. Swami has given us yet another opportunity to learn this most important mantra in Krishna Yajurveda. So learn Rudram, practice regularly, get blessed by Bhagavan and redeem your life. Sai Ram. Om Namo Bhagavate Rudraya. Om Namo Bhagavate Rudraya. Om Namo Bhagavate Rudraya. Om Namaste Rudramanyava. Om Namaste Rudramanyava. Om Namaste Rudramanyava. Udota Ishave Namaha. Utota Ishave Namaha. Utota Ishave Namaha. Namaste Astu Dhanvane. Namaste Astu Dhanvane. Namaste Astu Dhanvane. Bahubhyamutate Namaha. Bahubhyamutate Namaha. Bahubhyamutate Namaha. Yata Ishu Shivatama. Yata Ishu Shivatama. Yata Ishu Shivatama. Shivam Babhuvate Dhanuhu. Shivam Babhuvate Dhanuhu. Shivam Babhuvate Dhanuhu. Shivasharavyaya Tava. Shivasharavyaya Tava. Shivasharavyaya Tava. Tayano Rudramridaya. Tayano Rudramridaya. Tayano Rudramridaya. Yate Rudra Shiva Tanu. Yate Rudra Shiva Tanu. Yate Rudra Shiva Tanu. Aghora Papakashini. Aghora Papakashini. Aghora Papakashini. Tayanastanu Vashantamaya. Tayanastanu Vashantamaya. Tayanastanu Vashantamaya. Girishantabhijakashi. Girishantabhichakashih. Girishantabhichakashih. Yamishum Girishantahaste. Yamishum Girishantahaste. Yamishum Girishantahaste. Bibharsyastave. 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 Shivam Giritratam Kuru. Shivam Giritratam Kuru. Shivam Giritratam Kuru. Mahi Gumsi Purusham Jagat. Mahi Gumsi Purusham Jagat. Mahi Gumsi Purusham Jagat. Shivena Vachasatva. Shivena Vachasatva. Shivena Vachasatva. Girishachavadamasi. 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 Yatha nas sarvamijjagat. Yatha nas sarvamijjagat. Yatha nas sarvamijjagat. Ayakshmagum sumana asat. Ayakshmagum sumana asat. Ayakshmagum sumana asat. Adhyavochadadhivakta. Adhyavochadadhivakta.
अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् प्रथमो दैव्योऽभिषक् प्रथमो दैव्योऽभिषक् अहीगश्च सर्वान् जम्भयन् अहीगुश्च सर्वान् जम्भयन् अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः सर्वाश्च यातु धान्यः सर्वाश्च यातु धान्यः असौ यस्ताम्रो असौ यस्ताम्रो असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः अरुण उत बभ्रुः सुमङ्गलः अरुण उत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा ये चेमागुं रुद्रा ये चेमागुं रुद्रा अभितो दिक्षुः अभितो दिक्षुष अभितो दिक्षुष श्रिताः सहस्रशो वैशागम् श्रिता सहस्रशो वैशागुम् श्रिता सहस्रशो वैशागुम् हेड ईमहे हेड ईमहे हेड ईमहे असव्यो वसर्पति असौयो वसर्पति असौयो वसर्पति नीलग्रीवो विलोहितः नीलग्रीवो विलोहितः नीलग्रीवो विलोहितः उदैनं गोपा अदृशन् उतैनं गोपा अदृशन् उतैनं गोपा अदृशन् अदृशन्नुदहार्यः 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 उदैनं विश्वाभूतानि उतैनं विश्वाभूतानि उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः सदृष्टो मृडयातिनः सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय नमो अस्तु नीलग्रीवाय नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे सहस्राक्षाय मीढुषे सहस्राक्षाय मीढुषे अथोगे अस्य अथो ये अस्य अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः सत्त्वानोऽहं तेभ्यो करन्नमः सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्जधन्वनस्त्वम् प्रमुञ्च धन्वनस्त्वम् प्रमुञ्च धन्वनस्त्वम् उभयोरार्त्नियोर्ज्याम् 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 याश्च ते हस्त इषव याश्च ते हस्त इषव याश्च ते हस्त इषव पराता भगवो वप पराता भगवो वप पराता भगवो वप अवतत्यधनुस्त्वगुम् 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 सहस्राक्षशतेषु धे सहस्राक्षशतेषु धे सहस्राक्षशतेषु धे निषीद्य शल्यानां मुखा निशीर्य शल्यानां मुखा निशीर्य शल्यानां मुखा शिवो नः सुमना भव शिवो नः सुमना भव शिवो नः सुमना भव विद्यं धनुः कपर्दिनो विद्यं धनुः कपर्दिनो विद्यं धनुः कपर्दिनो विशल्यो बाणवागम् उत विशल्यो बाणवागुम् उत विशल्यो बाणवागुम् उत अनेशन्नस्येषव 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 आभुरस्य निशं गतिः आभुरस्य निशं गतिः आभुरस्य निशं गतिः याते हेतिर्मीडुष्टम याते हेतिर्मीढुष्टम
या ते हेतिर्मीढुष्टमा हस्ते बभूवते धनुः हस्ते बभूवते धनुः हस्ते बभूवते धनुः तयास्मान् विश्वत तयास्मान् विश्वत तयास्मान् विश्वत त्वमयक्ष्मया परिभुजा स्वमयक्ष्मया परिभुजा स्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नमस्ते अस्त्वायुधाय नमस्ते अस्त्वायुधाय अनातताय धृष्णवे अनातताय धृष्णवे अनातताय धृष्णवे उभाभ्यामुत ते नमो उभाभ्यामुत ते नमो उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने बाहुभ्यां तव धन्वने बाहुभ्यां तव धन्वने परिते धन्वनो हेतिः परिते धन्वनो हेतिः परिते धन्वनो हेतिः अस्मान् वृणक्तु विश्वतः अस्मान् वृणक्तु विश्वतः अस्मान् वृणक्तु विश्वतः अथो यगिषुधे अथो य इषुधे अथो य इषुधे तवारे अस्मन्निधेहितम् स्तवारे अस्मन्निधेहितम् स्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् नमस्ते अस्तु भगवन् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय विश्वेश्वराय महादेवाय विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्र्यम्बकाय त्रिपुरान्तकाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय त्रिकाग्निकालाय कालाग्निरुद्राय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय नीलकण्ठाय मृत्युञ्जयाय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय सर्वेश्वराय सदाशिवाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः श्रीमन्महादेवाय नमः श्रीमन्महादेवाय नमः